इतः परम अध्यक्षाणाम उद्बोधनम वर्तते। अस्माकं संस्कृत सप्ताह समारोहस्य मुख्य संयोजकाः अस्माकं परिसरस्य निदेशकाः अस्माकं सर्वेषामपि मार्गदर्शकाः व्याकरण शास्त्रेषु कृतभूरि परिश्रमाः साहित्यादि शास्त्रेषु अपि ख्यातिलब्धाः श्रीमन्तः वनमाली विश्वालमहाभागाः अत्र अध्यक्षपदं समलङ्कुर्वाणः सन्ति। तान् अहं निवेदयामि अध्यक्ष उद्बोधनेन अस्मान् अनुगृह्णन्तु इति। रामाय रामभद्राय रामचंद्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। वंदे सुरभाषां रम्यां हृद्यां सुललितां गिरं वंदे विश्वमनोज्ञां ताम वंदे संस्कृत मातर। संस्कृत सप्ताह समारोह अंतर्गत अंतर्जालीयस्मिन् संपूर्ति सत्रे सर्वादौ मंचस्थान ऑनलाइन मंचस्थान अंतर्जालीय मंचस्थान विदुषः प्रणम्य तथा सर्वांश्च ये अत्र समवेताः सन्ति तान् सर्वांश्च अत्र अभिवंद्य अभिनंद्य किञ्चित् तत्त्वं पुरस्कर्तुं समुच्चये। अस्य कार्यक्रमस्य मुख्यातिथयः प्रोफेसर सत्यजित् लायक महोदयः आचार्यः संस्कृत विभागाध्यक्षश्च कोलकाता विश्वविद्यालयस्य मुख्य वक्तारः प्रोफेसर रवींद्र कुमार पंडा महोदयः आचार्यः बड़ोदास्थस्य महाराज सयाजी राव विश्वविद्यालयस्य एवमेव सारस्वत वक्तारः प्रोफेसर विजयपाल शास्त्रिणः अस्मत् परिसरस्य आचार्यः साहित्य विभागाध्यक्षश्च तथा संयोजको अस्य संपूर्ण कार्यक्रमस्य डॉक्टर शैलेंद्र प्रसाद उनियाल महोदयः डॉक्टर उनियाल अनिल कुमार महोदयः तथा अन्ये सर्वे आचार्याः प्राध्यापकाः परिसरस्य जे अत्र संलग्नाः सन्ति अंतर्जाल माध्यमेन डॉक्टर सच्चिदानंद स्नेहिनः डॉक्टर कृपाशंकर शर्माणः डॉक्टर सुरेश शर्माणः डॉक्टर श्रीओम शर्माणः डॉक्टर वीरेंद्र सिंह बर्तवाल महोदयः डॉक्टर अरविंद गौड़ महोदयः एवमेव डॉक्टर दिनेशचंद्र पांडे महोदयः श्री पंकज कोटाल कोटियाल महोदयः श्री नवीन डोगरियाल महोदयः डॉक्टर गौतम चौधरी महोदयः डॉक्टर मनीष शर्माणः डॉक्टर मधुसूदन पांडेय महोदयः डॉक्टर अमन्द मिश्र महोदयः मन्ये सर्वेषां नामानि मया गृहीतानि असकृत नामानि न गृह्यन्ते कदाचित् केषाञ्चित् नामानि त्यक्तानि स्युः इति भीया तथापि प्रायः सर्वेषां परिसरीय प्राध्यापकानां नामानि मया उच्चारितानि एवं च ये सन्ति सफल संचालकाः अस्य कार्यक्रमस्य संपूर्ति सत्रस्य श्री जनार्दन सुवेदिनः अस्माकं परिसरस्य न्याय विभागीय प्राध्यापकाः तथा अस्माकं परिसरस्य जे सन्ति शोध छात्राः अन्ये च छात्राः तथा अंतर्जालीयस्मिन् कार्यक्रमे जे विद्वांसः छात्राः शोधार्थिनः जतः कुतः कुतोपि
अत्र संलग्नाः सन्ति तेषां सर्वेषां एकतन्त्रेण परिसरपक्षतः हार्दिकं स्वागतम् अभिनन्दनं च करोमि। वस्तुतः अस्मिन् अवसरे अतिथिरूपेण अस्माभिः संस्कृतभाषाशास्त्रसाहित्यानां त्रयाणां प्रतिनिधीनाम् उद्बोधनं श्रुतम्। अस्य कार्यक्रमस्य ये च आसन् सन्ति आसन् इति न वक्तव्यम्, इदानीं कार्यक्रमः प्रवर्तते, मुख्यातिथयः प्रोफेसर् सत्यजित् लायक् महोदयाः संस्कृतभाषां संस्कृतशास्त्रं च पोषयन्तः संवर्धयन्तः सन्ति। एते सन्ति सुप्रसिद्धाः वैदिकविद्वांसः, दर्शनशास्त्रेपि कृतभूरिपरिश्रमाः, दशाधिकशोधग्रन्थानां प्रणेतारः सम्पादकाः तथा चत्वारिंशदधिकानां शोधपुत्राणां प्रणेतारः महान्तः विद्वांसः। एवमेव अस्य कार्यक्रमस्य ये सन्ति सुनामधन्याः मुख्यवक्तारः आचार्याः रवीन्द्रकुमारपण्डामहोदयाः, ते च सन्ति कवयः, महाकवयः, कथाकाराः, उर्वी बलाका बनवल्यादि काव्यसंग्रहाणां रचयितारः, छिन्नछायादि कथासंग्रहाणां प्रणेतारः तथा महाराज सयाजीराव इत्यस्य महाकाव्यस्य प्रणेतारः। एतेषां महाकाव्यं गते वर्षे प्रकाशितं, तत् महाकाव्यं पुरस्कृतमपि। एते सन्ति महान्तः शोधविदः, विद्वांसः, शताधिकानां शोधपत्राणां शोधग्रन्थानां च प्रणेतारः। एवमेव ये च सन्ति सारस्वतवक्तारः पालशास्त्रिणः, ते भवन्ति महान्तो विद्वांसः, साहित्यशास्त्रमर्मज्ञः, योगायुर्वेदादिषु शास्त्रेषु कृतभूरिपरिश्रमाः। तेषां समेषाम् अतिथिनां भक्तॄणां च भूयो भूयः स्वागतम् अभिनन्दनं च करोमि। यथा संयोजकेन डाक्टर् अनिल्कुमार् महोदयेन आदौ वयं सूचिताः, अस्यैव अगस्त मासस्य एकविंशत् दिनाङ्कादारभ्य अद्यतनं दिनं यावत् संस्कृतसमाह सप्ताहसमारोहः अस्माभिः परिसरे सम्पाल्यते। एकविंशदिनाङ्के उद्घाटनं अध्ययनैः प्रतियोगिताः समायोजिताः, तासु प्रतियोगितासु ये च विजेतारः विजेश्च आसन् तांश्च अस्मिन् अवसरे अभिनन्द, ये च अत्र विजेतारः न सन्ति तेषामपि प्रस्तुतिः उत्तमा एव आसीत्। मया कार्यक्रमाः तत्र प्रतियोगिता कार्यक्रमाः श्रुताः, परन्तु पुरस्काराणां मर्यादा भवति, एवम् अस्माकं व्यवस्था आसीत्, अतः तेपि सर्वे अभिनन्दनीयाः परिपक्षतः। अनया औपचारिक्या भूमिकया स्वकीये अध्यक्षीये उद्बोधने संस्कृत भाषा साहित्य शास्त्राणां कामपि प्रशस्तिवाचं संक्षेपेण प्रस्तोतुम् इहे। उद्घाटनसत्रे गद्यबन्धम् आश्रित्य अध्यक्षीयम् उद्बोधनं प्रस्तुतमासीत्। मध्ये अन्यासां संस्थानां कार्यक्रमेषु अपि गद्यबन्धमेव समाश्रित्य स्ववक्तव्यं प्रस्तुतम्, किन्तु अद्य वर्तते सम्पूर्तिसत्रम्। नमाश्रित्य संस्कृतमातुः प्रशस्तिवाचं प्रस्तूमि।
वस्तुतः मया भारतीय विद्यावैभवम् इत्याख्यम् एकं काव्यम् अथवा इतिहासकाव्यं शास्त्रकाव्यं वा लिखितं तत्र संस्कृतविद्यावैभवम् इत्येकं खण्डं वर्तते तत एव कानिचन पद्यानि चित्वा श्रावयामि दैवीभागभिधा चेयं सुरभाषा सुसंस्कृता श्रेष्ठत्वं संस्कृतस्यास्य नामभिर्द्युत्यते शोकैः भाषा प्राकृतिकी चेयं न मृता न मरिष्यति मृतान् संजीवयत्येषा संजीवनी परा क्वचित् भेदैः सुसंस्कृता भाषा प्रकृति प्रत्ययादिभिः अन्वर्थनामलोकेस्याः संस्कृतं वै प्रसिद्ध्यति संस्करोत्यत्र भावांश्च शुद्धिं प्रापयति पुनः प्रसिद्ध्यति स्वरूपं च वाक्यविश्लेषणात्मकं तत्त्वसमीक्षणेनापि संस्कृतेयं मता क्वचित् संस्कारसंस्कृतिभ्यां तु स्थितिरस्या विशिष्यते नैवं भूतः समाजोऽत्र संस्कृतेन न शिक्षितः साहित्येनाथ शास्त्रेण क्वचिद् वा भाषया पुनः संस्कृतं हि समाजस्य चौषधं परमं मतं स्वास्थ्यमस्य समाजस्य संस्कृतेन नवीकृतं प्रभावितः समाजोऽत्र साहित्यैर्विविधैश्च वै प्राचीनाधुनिकैः काव्यैः दृश्यसव्या श्रव्यादिभिः पुनः शास्त्राणां च प्रभावोऽत्र समेषां दृश्यते क्वचित् वेदवेदाङ्गसाङ्ख्यादि दर्शनानां विशेषतः पुराणधर्मशास्त्रैश्च समाजः सुप्रभावितः विना चोपनिषद्विद्याः भारतं भारतः भारतं नहि विना चोपनिषद्विद्यां भारतं भारतं नहि भाषैव संस्कृतं नास्ति संस्कृतेः परिपोषकं वैदिकी भारतीयास्तु संस्कृतिर्वा सनातनी संस्कृते भारतस्यात्मा चानुस्यूतः पदे पदे भारतीयसंस्कृतेश्च रक्षणं संस्कृतेन वै भारतस्य प्रतिष्ठायां भूमिका महती जतः भारतीयसमाजोऽस्मात् कथं दूरे भवेत् पुनः या विद्या संस्कृते नास्ति सा नास्ति भारते क्वचित् संस्कृतं भारतं चैकं जपश्यति स पश्यति भारतस्य हितं जज्जत् सर्वथास्ति सुनिश्चितं संस्कृते निहितं तत्तत् सर्वदास्ति परीक्षितम् इदानीं विद्युद्गता भारतीयदर्शनस्य भाषैव संस्कृतं महत् ज्ञानविज्ञानयोर्भाषा भाषेयं साहित्यस्य वै विद्यावैभवमत्रत्यं भारतीयं च प्रायशः शास्त्रसाहित्यरूपेण संस्कृतेस्ति सुरक्षितं पारम्परिकविद्यानाम् उपविद्यः भवन्ति जाः दृष्टाः प्रोक्ताः समाश्च ताः संस्कृते चर्षिभिः पुनः पारम्परिकविद्यानाम् उपविद्यः भवन्ति जाः दृष्टाः प्रोक्ताः समाश्च ताः संस्कृते चर्षिभिः पुनः भारतीयाः समाः विद्याः पूर्वर्षिभिर्विचिन्तिताः अक्षुण्णाः स्तास्तथैवासन् संस्कृतेन सुरक्षिताः शास्त्रपरम्परा चात्र संस्कृतेऽपि सुरक्षिता प्राच्यार्वाचिनयोश्चात्र सेतुभूतं च संस्कृतम् आयुर्विद्या प्रदत्ता अस्ति विश्वाय संस्कृतेन वै प्राचीनेन प्राचीनैव न सा विद्या वैज्ञानिक्येऽपि सर्वथा अत्याधुनिकविद्यास्तु संस्कृतेऽपि सुरक्षिताः भूगर्भशास्त्रमत्रास्ति शास्त्रं वैज्ञानिकं पुनः रसायनं च यच्छास्त्रम् आधुनिकं सर्वथा
संस्कृते चास्ति विज्ञानम् आधुनिकं च भौतिकम् आविष्काराश्च जावन्तः आयुर्विज्ञान सम्मताः एवं शल्य चिकित्सा अपि सुश्रुतेन पुरस्कृता गाणितिकी च सा विद्या संस्कृतेन प्रवर्तिता गाणितिकी च सा विद्या संस्कृतेन प्रवर्तिता गणितस्य विधा सर्वा संस्कृतेस्ति सुचिन्तिता ज्यामित्या ज्योतिषां चात्र परिमितिश्च सांख्यिकी रेखागणितमप्यत्र संस्कृतेन पुरस्कृतम् मूलभूता दशसंख्याः संस्कृतसम्मताः पुनः विश्वाय शून्यमप्यत्र संस्कृतेन समर्पितम् प्राप्यते संस्कृते चात्र द्यूतक्रीडादिवर्णनम् अक्षश्च चतुरङ्गश्च संस्कृते वर्णितं क्वचित् अक्षश्च चतुरङ्गं च संस्कृते वर्णितं क्वचित् संगीतं संस्कृतेनापि संगीते संगीते संस्कृतेनापि योगदानं कृतं तेन सप्तस्वराः दत्ताः विश्वाय शास्त्रसम्मताः भाषा वैज्ञानिके शास्त्रे संस्कृतस्य स्थितिर्दृढा मूलं यूरोप भाषाणां संस्कृतं मन्यते पुनः महाकाव्यानि काव्यानि संस्कृते नाटकानि च श्रेष्ठानि चाभिमन्यन्ते भाषांतर प्रसंगतः भारतेस्तु विदेशे वा महान्तः पुरुषाश्च जे अनेकेषां प्रसिद्धिस्तु संस्कृतस्य प्रभावतः वेदोपनिषदां सारः वेदोपनिषदां सारश्चानुस्यूतः पदे पदे वचो विन्यास वैचित्र्यं तेषामत्र न संशय विवेकानन्दवाणीषु गान्ध्यरबिन्दयोः पुनः विवेकानन्दवाणीषु गान्ध्यरबिन्दयोः पुनः विनोवादी कबीराणां वाक्यो तत्त्वं च वैदिकम् भारतेस्तु विदेशे वा महान्तः पुरुषाश्च जे अनेकेषां प्रसिद्धिस्तु संस्कृतस्य प्रभावतः विद्यालयात् समारभ्य विश्वविद्यालयं यावत् महाविद्यालयेष्वेवं संस्कृतं पाठ्यते सदा पारंपरिक सामान्य विश्वविद्यालयेषु च विविधासु च संस्थासु धर्मसंगठने वै मठेष्वेव बहुष्वत्र मन्दिरेष्वाश्रमेषु च संस्कृतस्य शिक्षणं तु सर्वथा परिपोषितं कुत्रचित् औपचारिकम् अनौपचारिकं क्वचित् कुत्रचिदौपचारिकम् अनौपचारिकं क्वचित् संस्कृतशिक्षणं विश्वे शिक्षणेषु महीयते न चात्र भारते किन्तु विदेशेषु च केषुचित् विश्वविद्यालयेष्वेव संस्कृतं पठ्यते मुदा एवं बहूनि पद्यानि सन्ति विद्युदपि गता अस्ति भवन्तः सर्वे क्लान्ताः स्युः अतः समयमर्यादाम् अनुरुध्य अन्ते केवलं भरतवाक्यम् उच्चारयामि जयतात् संस्कृता विद्या लोकमङ्गलकारिणी जयतात् संस्कृतं शास्त्रं सर्वलोकोपकारकम् संस्कृतभाषया लोकः सुसंस्कृतो भवेद्यदि सुसंस्कृतसमाजस्य सुसंस्कृता भवेद्गतिः जयतात् संस्कृतं लोके जयेयुस्तदुपासकाः जयतात् भारतं लोके जयद् भारत भारती धन्यवादः यथा संस्कृतं तत्त्वं किं संस्कृतेन किं प्रदत्तम् इत्यादयः विषयः अस्माकं निदेशकवर्यैः यथा उद्बोधितम् अवश्यमपि वयं लाभान्विताः अतः परिसरस्य निदेशकवर्येभ्यः नैकेषु शास्त्रेषु कृतभूरिपरिश्रमेभ्यः श्रीमद्भ्यः वनमालिविश्वालमहोदयेभ्यः अहं प्रणतिपूर्वकं हार्दं कार्तज्ञं विनिवेदयामि।